सर्वेभ्यो नमो नमः। मम नाम आराधना आनंद। अहं दशमकक्षीया छात्रा। वयं सर्वे सद्य गणितशास्त्रे रियल नंबर्स इति प्रथमम् अध्यायं पठितवन्तः। तस्मिन् अध्याये परिमेयसङ्ख्यानां राशनल् नंबर्स विषये अपि अधीतवन्तः। अस्माकं दशमकक्षायाः आर्एस् अगर्वाल् पुस्तके तस्मिन् अध्याये अस्ति एषः प्रश्नः। त्रिचतुर्करण्योर् मध्ये एकां परिमेयसङ्ख्यां लभन्ता। Find the rational number between √3 and √4. विविध पद्धतिभिः वयम् अस्य प्रश्नस्य उत्तरं प्राप्तुं शक्नुमः। अद्य वयम् एकां पद्धतिं पठिष्यामः यत्र रेखागणितस्य प्रयोगेन यूसिंग जियोमेट्री वयम् अस्य प्रश्नस्य उत्तरं प्राप्स्यामः। एषा पद्धतिः शुल्बसूत्रेषु तेषां व्याख्यानेषु च वर्णिता। षड् वेदाङ्गानि सन्ति येषु कल्पशास्त्रम् एकम्। कल्पशास्त्रेषु शुल्बसूत्राणि एकं भागम्। तानि अति प्राचीनानि अपि च 800-200 वर्षाणि पूर्वं विरचितानि। They were written 2800 years ago. शुल्बसूत्राणि अनेकानि, यथा बौधायनशुल्बसूत्र, आपस्तम्भशुल्बसूत्र, कात्यायनशुल्बसूत्र इत्यादीनि। शुल्बसूत्रेषु एव प्रसिद्धः राइट ट्रायंगल थियरम अपि वर्णितम्। शुल्बसूत्रेषु ज्यामिति विषये अनेकानि सूत्राणि सन्ति। प्रधानतया तानि वेदिनिर्माणं कंस्ट्रक्शन ऑफ फायर ऑल्टर्स वर्णयन्ति। अस्तु, इदानीम् आर्एस् अगर्वाल् प्रश्नस्य विषये प्रथमम् अस्माभिः ज्ञातव्यं यत् कथं रेखागणितस्य प्रयोगेन वयम् ईदृशस्य प्रश्नस्य उत्तरं प्राप्तुं शक्नुमः। रेखागणितस्य अस्य प्रश्नस्य च सम्बन्धः कः इति ज्ञातव्यः। सम्बन्धः अयमेव। समचतुरस्रस्य क्षेत्रं यः करणि त्रिक् करोति सः त्रिकरणि इति उच्यते। समचतुरस्रस्य क्षेत्रं यः करणि त्रिक् करोति सः त्रिकरणि इति उच्यते। अतः अनेन दृष्टिकोणेन अस्य प्रश्नस्य उत्तरं प्राप्तुम् अस्मभ्यं किम् आवश्यकम्? एकः समचतुरस्रः आवश्यकः यस्य क्षेत्रं त्रिचतुर्योः मध्ये अस्ति, अपि च अस्य करणी एका परिमेयसङ्ख्या भूतव्या। यदि क्षेत्रं त्रिचतुर्योः मध्ये अस्ति तदा अवश्यमेव करणी त्रिचतुर्करण्योः मध्ये भविष्यति। एतदेव वयम् इच्छामः। अधुना ईदृशं समचतुरस्रं कथं प्राप्तव्यं तद् द्रक्ष्यामः। उत्तरप्राप्तिपद्धतेः संक्षेपः अयमेव। प्रथमं वयम् एकं त्रिक्षेत्रदीर्घचतुरस्रं स्वीकरिष्यामः। तत्पश्चात् तस्य कर्तनलेपनं कृत्वा by cutting and pasting एकखण्डसहितसमचतुरस्रस्य a square with a square hole तस्य निर्माणं करिष्यामः। अस्य समचतुरस्रस्य क्षेत्रं कियत्? अस्य क्षेत्रं तु वर्णयुतक्षेत्रस्य अपि च खण्डक्षेत्रस्य सङ्कलनमस्ति। वर्णयुतक्षेत्रम् अत्र 3 अस्ति। यदि खण्डस्य क्षेत्रम् एकतः न्यूनं भवेत् तदा बृहत् समचतुरस्रस्य क्षेत्रं त्रिचतुर्योः मध्ये भविष्यति। एतदेव अस्माभिः अभीष्टम्। इदानीं कथम् एकः दीर्घचतुरस्रः खण्डसहितसमचतुरस्रः करणीयः इति पश्यामः। अस्ति एषः त्रिक्षेत्रदीर्घचतुरस्रः यस्य पार्श्वमानि लेन्थ् 3, तिर्यङ्मानि ब्रेड्थ् च 1। वयम् इदानीं तिर्यङ्मानीं करणीं कृत्वा अस्मात् एकक्षेत्रसमचतुरस्रस्य विभजनं करिष्यामः। अस्य तिर्यङ्मानीं करणीं कृत्वा अस्मात् एकक्षेत्रसमचतुरस्रस्य विभजनं करिष्यामः। साम्प्रतम् अहं शेषभागं नारङ्गवर्णेन दर्शयामि। शेषम् अधुना द्विधा विभज्य एतद् भागम् अस्य समचतुरस्रस्य उपरि स्थापयिष्यामः। शेषभागं द्विधा विभज्य एतत् अस्य उपरि स्थापयिष्यामः। अधुना पश्यन्तु, एतत्तु एकः खण्डसहितसमचतुरस्रः यत्र खण्डस्य करणि 1 अपि च बृहत् समचतुरस्रस्य करणि 2। अधुना एषः अस्माभिः अभीष्टः समचतुरस्रः वा? दृष्ट्वा वदन्तु, अस्य खण्डस्य क्षेत्रं कियत्? अस्य क्षेत्रं तु
एकमस्ति, अस्य खण्डस्य क्षेत्रं तु एकम्, अतः बृहत् समचतुरस्रस्य क्षेत्रं चतुर्भवति। परन्तु अस्माभिः तु त्रिचतुर्योः मध्ये आवश्यकः, अतः किं करणीयम्? यदि वयं वर्णयुतक्षेत्रात् द्वौ पट्टौ कर्तयित्वा खण्डे लेपयिष्यामः, तदा अवश्यमेव खण्डस्य क्षेत्रम् एकतः न्यूनं भविष्यति, अपि च सः समचतुरस्रः अस्माकं कृते योग्यः भविष्यति। अतः अधुना कर्तनं करणीयम्, परं कर्तनमपि सावधानपूर्वकं करणीयम्। एतयोः पट्टयोः क्षेत्रं खण्डस्य क्षेत्रात् अधिकमपि न भूतव्यम्। अतः यदि चतुर्थं भवेत्, यदि 1/4 भवेत्, तदा पट्टयोः क्षेत्रं कियत् भविष्यति? एतयोः क्षेत्रं 2 × 3 × चतुर्थम् अस्ति, तदेकं भवति, यत् अस्माकं खण्डस्य क्षेत्रात् अधिकं नास्ति, अतः चतुर्थं भवेत्। इदानीं वयम् एतयोः कर्तनं करिष्यामः, तत्पश्चात् खण्डे लेपयिष्यामः। इदानीं पश्यन्तु, पुनः एकः खण्डः दृश्यते। कुतः आगतः अयं खण्डः? कर्तनसमये एतद् भागं द्वयोः पट्टयोः आसीत्। यदा वयं प्रथमपट्टस्य कर्तनं कृतवन्तः, द्वितीयपट्टात् एतद् भागं निर्गतम्। एषः खण्डः एव अत्र दृश्यते। अस्य खण्डस्य करणि चतुर्थमस्ति, अपि च अस्य बृहत् समचतुरस्रस्य करणि पादोन 2 - 1/4। अधुना एषः अस्माकं कृते योग्यः वा? अस्माकं कृते एषः समचतुरस्रः योग्यः, यतः खण्डस्य क्षेत्रम् एकतः न्यूनम्, अतः बृहत् समचतुरस्रस्य क्षेत्रं त्रिचतुर्योः मध्ये अस्ति, अपि च अस्य करणि एका परिमेयसङ्ख्या। अतः पादोन 2 अस्य प्रश्नस्य एकम् उत्तरम्। अनया पद्धत्या एतदपि सिद्धं भवति यत् न केवलं पादोन 2, परं पञ्चमोन 2, षष्ठमोन 2, सप्तमोन 2 एतानि सर्वाणि 1/2 - 1/5, 2 - 1/6, 2 - 1/7 एतानि सर्वाणि अस्य प्रश्नस्य उत्तराणि। एतत् कथं सम्भवति? भवन्तः चिन्तयन्तु। अन्यमपि एकं वैशेष्यम् अस्याः पद्धतेः। पश्यन्तु, प्रथमं वयम् एकं त्रिक्षेत्रदीर्घचतुरस्रं स्वीकृतवन्तः। तस्य कर्तनलेपनं सर्वं कृत्वा एका खण्डसहित समचतुरस्रस्य निर्माणं कृतवन्तः। तस्मात् द्वौ पट्टौ कर्तयित्वा तस्मिन् खण्डे लेपितवन्तः। किमभवत् तदा? पुनः एकः सखण्डसमचतुरस्रः अभवत्। अस्य खण्डस्य क्षेत्रं तु प्रथमखण्डस्य क्षेत्रात् न्यूनमासीत्। साम्प्रतं यदि अस्मात् समचतुरस्रात् वयं द्वौ पट्टौ कर्तयित्वा अस्मिन् खण्डे लेपयिष्यामः, किं भविष्यति? पुनः एकः सखण्डसमचतुरस्रः भविष्यति। अनेन किं दर्शितम्? एतत्तु अनन्तं चलिष्यति, अपि च प्रत्येककर्तनात् नूतनखण्डस्य क्षेत्रं न्यूनं न्यूनं जायते, अपि च प्रत्येककर्तनात् नूतनसमचतुरस्रस्य अश्रः त्रिकरणी समीपे समीपे आगच्छति। अनया पद्धत्या एव सम्भवतः शुल्बकारः शुल्बसूत्रेषु द्विकरणीविषये ऑन द रैशनल अप्रोक्सिमेशन ऑफ रूट 2 तस्मिन् विषये एतत् सूत्रं विरचितवान्। एतत् बौधायन शुल्बसूत्रात् सूत्रं 2.12 अस्ति। अत्र उक्तं प्रमाणं तृतीयेन वर्धये तच्चतुर्थेन आत्मचतुस्त्रिंशेन पूर्णेन सविशेषः इति। Root 2 is approximately 1 plus 1/3 plus 1/3 into 4 minus 1/3 into 4 into 34. एतदेव सूत्रम्। अस्तु, साम्प्रतं गृहपाठं विना तु अध्ययनं कथं सम्पूर्णं भविष्यति? अतः अहमपि किञ्चित् गृहपाठं दास्यामि। रूट 17.5 अपि च रूट 17.5001 एतयोर्मध्ये एकां परिमेयसङ्ख्यां लभन्ताम्। अहमस्य उत्तरम् अनया पद्धत्या अतिसौलभ्येन प्राप्तवती। भवन्तः अपि अस्य उत्तरं प्राप्तुं प्रयत्नं कुर्वन्तु। अनया पद्धत्या प्राप्तुम् अन्यपद्धतिभिः च प्राप्तुं प्रयत्नं कुर्वन्तु। तत्पश्चात् अस्या
अवश्यमेव अतिरम्यः अभ्यासः भविष्यति। भवत्सर्वेभ्यो मम धन्यवादाः, अध्यापिकाभ्यः चापि विशेषधन्यवादाः। पुनः सर्वेभ्यो नमस्काराः।